ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे तत्र वयं सर्वादौ सूत्रं पठितवन्तः विभाषापरावराभ्याम् इति। तत्र पर अपि च अवर इति आभ्यां शब्दाभ्याम् अतसुच् प्रत्ययः विकल्पेन भवति, पक्षे अस्तातिः इति प्रत्ययः भवति इति तस्य अर्थः दृष्टः। परतः अवरतः परस्तात् अवरस्तात् इत्यादीनि च रूपाणि तत्र साधितानि। ततः अञ्चेर्लुक् इति अग्रिमं सूत्रं तत्र पठितम्। अञ्चत्यन्तात् दिक्शब्दात् अस्तातेः लुक् स्यात् इति तस्य अर्थः दृष्टः। लुक् तद्धितलुकि इत्यनेन स्त्रीप्रत्ययस्य लुकि सति तत्र प्राच्यां प्राच्याः प्राचीवादिक् इति एषु अर्थेषु प्राक् इति रूपम् अस्माभिः साधितं। ततः परम् उदीच्याः उदीचीवादिक् इति एषु च अर्थेषु, अर्थात् उदीच्यां दिशि उदीच्याः दिशः उदीची दिक् इति वा अर्थे तत्र उदक् शब्दः अस्माभिः साधितः। ततश्च देशे कालेपि एवमेव, नाम देशार्थे कालार्थे अपि एवमेव रूपाणि भवन्ति इति च अपि अस्माभिः तत्र पठितं। तदनन्तरं तत्र उपर्युपरिष्टात् इति सूत्रम् अस्माभिः पठितं। तत्र अस्तातेर्विषये ऊर्ध्वशब्दात् अस्य नाम कस्य ऊर्ध्व इति नैव ऊर्ध्वशब्दस्य उप आदेशः स्यात् रिल् रिष्टातिलौ च प्रत्ययौ भवतः इति सूत्रस्य अर्थः दृष्टः। उपरि उपरिष्टाद्वा वसति, उपरि आगतः उपरिष्टादागतः उपरि रमणीयम् उपरिष्टादरमणीयं वा इत्यादीनि तत्र सर्वाणि उदाहरणानि अस्माभिः चिन्तितानि विचारितानि। तदनन्तरं पश्चात् इति सूत्रं पठितम्। अपरस्य पश्चभावः आतिश्च प्रत्ययः अस्तातिविषये भवति इति तस्य अर्थः अस्माभिः दृष्टः। ततः अग्रे उत्तराधरदक्षिणादातिः इति सूत्रं पठितम्। उत्तर अधर दक्षिण इति आभ्याम् अस्तातेः अर्थे आति प्रत्ययः भवति इति तस्य अर्थः अपि अस्माभिः दृष्टः। उत्तरात् अधरात् दक्षिणात् इत्यादीनि रूपाणि क्रमशः साधितानि। ततः परम् एनवन्यवरस्यामदूरे पञ्चम्याः इति सूत्रं पठितम्। उत्तरादिभ्यः एनव्वा स्यात् अवधिमतोः सामीप्ये पञ्चमीं विना इति तस्य अर्थः दृष्टः। उत्तरेण अधरेण दक्षिणेन इत्यादीनि उदाहरणं साधितानि। पक्षे यथा स्वं प्रत्ययाः इति, नाम पक्षे अन्येषु अर्थेषु अपि यथा प्रत्ययाः अत्र भवन्ति इति पठितम्। अग्रे तत्र उक्तम् इह केचित् उत्तरादीन् अननुवर्त्य दिक्शब्दमात्रात् एन आहुः, नाम उत्तरादयः अत्र नानुवर्तन्ते, दिक्शब्दमात्रादेव अत्र एन प्रत्ययः भवति। अतः ते तु केवलं पूर्वेण ग्रामम् अपरेण ग्रामम् इत्येव तत्र उदाहरन्ति इति तत्र अस्माभिः दृष्टं। तदनन्तरं सूत्रं पठितं दक्षिणादाच् इति। अस्तातेर्विषये दक्षिण इति शब्दात् आच् इति प्रत्ययः भवति। तत्र अत्रापि अपञ्चम्याः इत्यस्य अनुवर्तनं भवति, अतः अपञ्चम्याः इत्येव इति तत्र उक्तं। तस्मात् दक्षिणादागतः इति विग्रहे सति तु तदिदम् उदाहरणं न भवति इति अस्माभिः पठितं। ततः
तत्र अग्रे सूत्रं पठितम् आहि च दूरे इति। तत्र आहि च दूरे इत्यस्य सूत्रस्य अर्थः दृष्टः यत् दक्षिणाशब्दात् आहि इति प्रत्ययः भवति अस्तातेः अर्थे इति। दूरार्थः अपि तत्र अन्तर्भवति इति। तत्र दक्षिणात् दूरे आहि स्यात् इति अर्थः दृष्टः। अत्र दूरार्थः एव अस्ति। चादाच् नाम चादत्र आच् इति प्रत्ययः अपि भवति। समीचीनं। तस्मात् दक्षिणा हि दक्षिणा इति रूपद्वयम् अस्माभिः साधितं। ततः परम् उत्तराच्च इति सूत्रं पठितम्। आच् अपि च आहि इत्येतौ प्रत्ययौ उत्तरशब्दात् भवतः उक्ते अर्थे। तत्र उत्तराहि उत्तरा इति रूपद्वयं तत्रापि साधितं। ततः संख्याया विधार्थे धा इति अग्रे सूत्रम् अस्माभिः पठितं। तत्र तस्य अर्थः दृष्टः क्रियाप्रकारार्थे वर्तमानात् संख्याशब्दात् स्वार्थे धा स्यात् नाम धा प्रत्ययः भवति इति तस्य अर्थः दृष्टः। चतुर्धा पञ्चधा इति रूपद्वयं तत्र साधितं। समीचीनम् इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च तत्र तद्धितेषु प्रागिवीयप्रकरणस्य तत्र द्वितीयः पाठः अस्माकं क्रमे सम्पन्नः। अधुना तावत् तद्धितेषु प्रागिवीयप्रकरणस्य तृतीयः पाठः अस्माकं क्रमे तत्र आरब्धः भवति। समीचीनं। तत्र सूत्रम् अस्ति अग्रे अधिकरणविचाले च इति। सूत्रे द्वे पदे स्तः। अधिकरणविचाले इति एकं पदं भवति, च इति च अपरं पदं भवति। सम्यक्। तत्र प्रकृतसूत्रं प्रति संख्याया विधार्थे धा इति सूत्रं संख्यायाः इति पदवर्जम् अनुवर्तते। ततः संख्यायाः इत्यपि अनुवर्तते। संख्यायाः धा एवं संख्यायाः धा इति द्वयमेव अनुवर्तते। विधार्थे वर्जम् अनुवर्तते। नाम मया पूर्वं सङ्गतमुक्तं संख्यायाः इत्यस्य तु अनुवृत्तिः भवत्येव, परन्तु विधार्थे इत्यस्य अनुवर्तनम् अत्र न भवति। संख्याया विधार्थे धा इत्यस्मात् सूत्रात्। समीचीनम्। अपि च प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतस्माच्च वा इति अपि अनुवर्तते। सम्यक्। सूत्रार्थः कर्तव्यः वर्तते। मूले पश्यामः। मूले उक्तवान् सूत्रार्थं, परन्तु ततः पूर्वं व्याख्याता किञ्चित् बोधयन् अस्ति, तत् पश्यामः। अधिकरणं द्रव्यम्। अधिकरणशब्दात् अत्र द्रव्यार्थः ग्राह्यः। अधिकरणं नाम द्रव्यं कथयति तस्य विचालनं अधिकरणस्य विचालः अर्थात् विचालनम् एवं खलु। संख्यान्तरापादनं नाम अन्यस्याः संख्यायाः आपादनम् इति तत्र उच्यते। आपादनं नाम तत्र यत्र बह्व्यः संख्याः भवन्ति तासां बह्वीनां संख्यानां परिवर्तनविशेषः अथवा व्युत्क्रमणविशेषः, तद् उदाहरणे इतोपि स्पष्टी भविष्यति। तादृशः यः परिवर्तनविशेषार्थः भवति, तादृशपरिवर्तनार्थे गम्यमाने संख्यावाचकात् शब्दात् स्वार्थे धा प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति।
तदेव कथयति व्याख्याता। तदाह द्रव्यस्येति मूले कथयति द्रव्यस्य संख्यान्तरापादने संख्यान्तरस्य आपादने संख्यायाः धा स्यात्। नाम संख्यावाचकात् शब्दात् धा इति प्रत्ययः भवति। इदानीं संख्यायाः आपादनम् इत्यस्य इतोपि सरलतया अर्थं कृत्वा व्याख्याता कथयन्नस्ति, पश्यामः। कथयति संख्यान्तरापादनं च न्यूनसंख्यस्य अधिकसंख्याकरणं। नाम न्यूना संख्या यस्य तस्य अधिकसंख्याकरणम्, अधिका संख्या यस्य तत् अधिकसंख्यः सः अधिकसंख्या। अतः तादृश न्यूनसंख्यः यः वर्तते तस्य अधिकसंख्याकरणं। वस्तुतः न्यूनसंख्यावान् यः वर्तते सः अधिकां संख्यां प्राप्नोति यया क्रियया अथवा येन कार्येण। तद् संख्यान्तरापादनम् इत्युच्यते। एतावदेव न, वैपरीत्येनापि इदमुच्यते। अग्रे कथयति अधिकसंख्यस्य न्यूनसंख्याकरणं च इति। एवं खलु, अधिकसंख्याः यः वर्तते, अधिका संख्या यस्य सः अधिकसंख्या, तस्य न्यूनसंख्याकरणं, तस्य न्यूनाः संख्याः क्रियन्ते यत्र तत् संख्यान्तरापादनम् इत्युच्यते। समीचीनम् इति सामान्येन तत्र अधिकरणविचारे इत्यस्य कः अर्थः वर्तते। एवं खलु इति तु अस्माभिः श्रुतं तावदेव। उदाहरणे इतोपि स्पष्टी भविष्यति विषयः अत्र। अग्रे कथयति आद्ये उदाहरति इति। नाम अर्थद्वयं तत्र स्वीकृतं खलु। किं यत् न्यूनसंख्यस्य अधिकसंख्याकरणं संख्यान्तरापादनम् इति भवति। अधिकसंख्यस्य न्यूनसंख्याकरणं चापि संख्यान्तरापादनम् इति भवति। समीचीनं। तर्हि तत्र कथयति आद्ये उदाहरति एकं राशिं पञ्चदः कुरु इति। मूले उदाहरणं द्रष्टुं शक्नुमः वयं। तत्र एकं राशिं पञ्चदः कुरु इति। एवं खलु, कोऽर्थः? नाम एकः कश्चन राशिः वर्तते, तस्य पञ्चसु स्थलेषु अथवा पञ्चसु भागेषु विभागं कुरु इति कस्यचित् कृते आदेशः दीयमानः वर्तते। एवं खलु। द्वितीये तु अनेकम् एकधा कुरु इत्युदाहर्यं। नाम द्वितीयः यः अर्थः वर्तते कः? तत्र विचालनम् इत्यस्य यः अर्थः वर्तते कः? संख्यान्तरापादनम् इत्यस्य द्वितीयः अर्थः कः पठितः? अधिकसंख्यस्य न्यूनसंख्याकरणम् इति। अधिकसंख्यः यः वर्तते तस्य न्यूनसंख्याकरणं भवति। एवं किल। अतः तत्र इदम् उदाहरणं भवति। तद् मूलेन दत्तं, परन्तु व्याख्यात्रा तद् दीयमानं वर्तते। अनेकम् एकधा कुरु इत्युदाहर्यं। नाम एकम् अनेकधा कुरु। तर्हि अनेकमिति अधिकसंख्यात्वं भजते। एकधा कुरु, तर्हि एकधा कुरु इत्यत्र न्यूनसंख्याकरणत्वं वर्तते। अतः अत्र विचालनत्वं वर्तते। द्रव्यस्य संख्यान्तरापादनत्वं वर्तते। एवं खलु। एकं राशिं पञ्चदः कुरु, तत्रापि संख्यापादनत्वं वर्तते, परन्तु संख्यापादनत्वस्य प्रथमः अर्थः तत्र अस्ति इति भावः। समीचीनम्। एतं भावं मनसि कृत्य एव अस्माभिः अत्र उदाहरणेषु सूत्रस्य तस्य अर्थस्य च समन्वयनं कर्तव्यं भवति। अग्रे कथयति इह राशिविषयकः एव प्रकारः गम्यते, न तु क्रियाप्रकारः इति सूत्रारम्भः। एवं खलु। तत्र विधा इत्यनेन प्रकारार्थः गतसूत्रे अस्माभिः दृष्टः खलु। तत्र व्याख्यात्रापि उक्तं यत् विधाशब्दस्य अर्थः प्रकारः, विधार्थः इति व्याख्यात्रापि उक्तं खलु।
अतः तत्र प्रकृते विधौ इति नाम राशिविषयकः एव प्रकारः अत्र स्वीक्रियते। समीचीनम्। अन्यार्थकः प्रकारशब्दः तु प्रकारः तु अत्र न स्वीक्रियते, नाम क्रियाप्रकारः तु अत्र न स्वीक्रियते, राशिप्रकारः एव अत्र स्वीक्रियते। अत एव एकं राशिं पञ्चधा कुरु। सः राशिः तु यः कोऽपि भवितुमर्हति, धान्यराशिः वा धनराशिः वा, एवं किल। तत्र सुवर्णराशिः वा कीदृशोऽपि भवितुमर्हति सः राशिः। एतदर्थमेव अयं सूत्रारम्भः कृतः वर्तते। अन्यथा तु सङ्ख्याया विधार्थे धा इत्यनेन एव अत्र यानि रूपाणि अस्माभिः साधितानि, किं पञ्चधः एकधः, तेषां तु गतसूत्रेण एव सिद्धिः भवितुमर्हति, परन्तु कश्चन अर्थगतः भेदः अत्र अस्त्येव इति कृत्वा एव अयं सूत्रारम्भः तत्र कृतः वर्तते इति भावः। समीचीनम्। अग्रे तत्र सूत्रम् इदानीं पठनीयमस्ति। अग्रिमं सूत्रं तद्वर्तते एवम्: एकाद्धोऽध्यमुयन्यतरस्य इत्यस्ति। तत्र प्रथमं पदं भवति एकाद्धो नैव इति तु पदद्वयं जातं। प्रथमं पदं भवति एकात् इति, ततः द्वितीयं पदं भवति धो, एवं किल। तृतीयं पदं भवति ध्यमुय्, चतुर्थं पदं भवति अन्यतरस्यां। वयं जानीमः एकात् इति पञ्चम्यन्तं भवति, यद्यपि तत्र सामान्यतया निर्देशार्थम् एकात् इति प्रयुक्तं, नाम प्रातिपदिकस्यैव निर्देशमात्रत्वं तत्र वर्तते। वस्तुतः सर्वनामस्थानसंज्ञः यदा व्यवह्रियते, नाम सर्वनामसंज्ञत्वेन यदा व्यवहारः भवति तदा तु एकस्मात् इत्युच्यते, एवं किल। तर्हि प्रकृते अत्र धः द्वितीयं पदं भवति, तत्पदं तु षष्ठ्यन्तं पदं भवति, एवं किल। यथा विश्वपा इत्यस्य विश्वपः इति भवति, तद्वत् धा इति आकारान्तस्य धः इति षष्ठ्यन्तं भवति। ध्यमुय् इति विधीयमानं प्रथमान्तं वर्तते। अन्यतरस्याम् इति तत्र विभक्तिप्रतिरूपकम् अव्ययं च इदं भवति। समीचीनं। ततः तत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते चापि अधिकाराः तत्र अनुवर्तन्त एव। समीचीनं। ततः सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता किञ्चित् कथयन्नस्ति, तद् द्रष्टव्यम्। एकात् धः इति छेदः, नाम एक इत्यस्मात् ध इति प्रत्ययो भवति। अग्रे कथयति धा शब्दस्य धः इति षष्ठ्येकवचनं, नाम धा इति यः शब्दः वर्तते तस्य स्थाने धः नैव, तस्य षष्ठीविभक्तेः एकवचनमिदं भवति इति पूर्वमुक्तमेव। अग्रे कथयति एकशब्दात् परस्य धा प्रत्ययस्य ध्यमुयादेशः स्यात् इत्यर्थः इति अस्ति सूत्रस्य अर्थः। नाम एकशब्दात् परतः यः धा प्रत्ययः विहितः भवति, केन? सङ्ख्याया विधार्थे धा, तस्य धा प्रत्ययस्य स्थाने ध्यमुय् इति आदेशः भवति। ततः तत्र रूपं साध्यते ऐकध्यं। तत्र मम पुस्तके मूले ऐकारस्य मात्रा न दृश्यते, अतः सः लेखनदोषः वर्तते, सा मात्रा तत्र योजनीया। ऐकध्यं। समीचीनं। कथम् अत्र नाम विग्रहः कथं वक्तव्यः चेत् तत्र वस्तुतः पृथक्तया विग्रहः अत्र भवेत् वा इति द्रष्टव्यम्। अथवा एकस्य पञ्चधा अथवा तत्र एकधा,
एकेन प्रकारेण, यतः विधार्थः नाम प्रकारार्थः इत्युक्तं खलु, एवं रीत्या विग्रहः वक्तुं शक्येत। अतः धा प्रत्ययः भवति, धा प्रत्ययस्य स्थाने ध्यमुञ् इति आदेशः भवति। ध्यमुञ् इत्यस्य तत्र ध्यम् इति अवशिष्यते। ञकारस्य इति संज्ञा भवति, उकारः उच्चारणार्थकः भवति, ञकारः ञित् वर्तते इति कृत्वा ञित्वात् तत्र आदिवृद्धिः भवति। अतः एक इत्यत्र यः एकारः वर्तते तस्य एकारस्य स्थाने ऐकारः भवति। समीचीनम्। अतः ऐकध्यम् इति रूपं तत्र सिद्धं भवति। ऐकध्यं सुप्रत्ययः तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति, ऐकध्यम् इति रूपं साधितं भवति। समीचीनम्। अग्रे कथयति, न च एकशब्दात् ध्यमुञ् प्रत्ययः स्वतन्त्रो विधीयताम्। नाम धास्थाने ध्यमुञ् इति आदेशः कुतः? एकशब्दात् ध्यमुञ् इत्येव भवेत् इति न वक्तव्यम्। कुतः कथयति, न तु धा प्रत्ययस्य आदेशः इति वाच्यम्, तदेव कथयन्नस्ति। नाम स्वतन्त्रः एव ध्यमुञ् प्रत्ययः विधीयतां, धा प्रत्ययस्य स्थाने अयम् आदेशः भवतु इति तु न वक्तव्यम्। यदि धा प्रत्ययस्य स्थाने ध्यमुञ् इति आदेशः नोच्येत तर्हि किं स्यात्? तदेव अग्रे कथयति। तथा सति अधिकरणविचारे इति सन्निहितत्वात् आपत्तेः। एवं खलु। नाम तथा चेत् नाम सन्निहित तत्र अधिकरणविचारे च इति खलु सूत्रम् अस्माभिः पठितं। तथा चेत् कथयामः तर्हि अधिकरणविचारे च, अधिकरणविचारे एव नाम अधिकरणविचारार्थे एव इति अत्र अवगन्तव्यम्। एव सन्निहितत्वात् आपत्तेः, नाम तस्य एव अर्थस्य अत्र उपस्थितिः स्यात्, सः तु अर्थः अत्र नापेक्षितः इति अवधानं कर्तव्यम्। अतः धा इत्यस्य स्थाने एव ध्यमुञ् इति वक्तव्यः। समीचीनम्। तत्र अधिकरणविचारे च इत्यनेन सूत्रेण तु साक्षात् धा प्रत्ययः न उच्यते खलु। नाम तत्र अनुवृत्त्या धा प्रत्ययः आगच्छति, तेन तु अर्थः केवलः उच्यते। अतः तस्य अर्थस्यापि अत्र सङ्क्रमणं स्यात्, तस्य अर्थः अत्र तु नापेक्षितः इति भावः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे तत्र भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रिमं च सूत्रं भवति एवं, द्वित्र्योश्च धमुञ् इति। तत्र द्वित्र्योः इति एकं पदं भवति। षष्ठीविभक्तिः अत्र वर्तते, पञ्चम्यर्थे षष्ठीविभक्तिः च एषा भवति। च इति अव्ययपदं भवति। ततः धमुञ् इति तृतीयं पदं भवति, प्रथमान्तं च तद् भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। एकाद्धो ध्यमुञ्यन्यतरस्याम् इत्यस्मात् सूत्रात् अन्यतरस्याम् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र अनुवर्तन्ते। एवं खलु। अपि च गतसूत्रे ऐकध्यम् इति तु भवति एव, पक्षे धा अपि भवति एव, यतोहि अन्यतरस्यां तस्मिन्नेव सूत्रे खलु पठितं पदम्। अतः पक्षे एकधा इत्यपि रूपम् अस्माभिः अत्र ज्ञेयम्। समीचीनम्। किम् उक्तवान्? षष्ठ्यर्थे पञ्चमी, नाम द्वित्र्योः नैव षष्ठीपञ्चम्यर्थे इत्युक्तं। नाम द्वित्र्योः इत्यत्र या षष्ठी अस्ति श्रूयमाणा, सा षष्ठी पञ्चम्यर्थे भवति इति भावः। समीचीनं। कथयति, धः इति अन्यतरस्याम् इति च अनुवर्तते, तदुक्तमेव। तदाह आभ्याम् इति नाम सूत्रार्थं कथयति। तत्र मूले
सूत्रार्थः उक्तः वर्तते। आभ्यां धा इत्यस्य धमुञ् स्याद् वा? आभ्यामपि धा इति प्रत्ययः एव विधीयते, तस्य विकल्पेन धमुञ् सत्यम्, अत्र प्रत्ययः भिन्नः अस्ति। धमुञ् भिन्नः वर्तते, ध्यमुञ् इति भिन्नः वर्तते। ध्यमुञ् यः च एकाद्धो ध्यमुञ्यन्यतरस्याम् इत्यनेन पठितः। धमुञ् इति तु भिन्नः एव प्रत्ययः वर्तते। समीचीनम्। अतः तदेव नाम मूले सूत्रार्थः उक्तः एव। अतः द्वैधं द्विधा इति रूपद्वयं साधनीयं। व्याख्याता कथयति परस्य इति शेषः, नाम आभ्यां परतः विद्यमानः यः धा प्रत्ययः सङ्ख्याया विधार्थे धः इत्यनेन यः विधीयते, तस्य स्थाने धमुञ् इति आदेशः भवति। अतः विकल्पेन भवति, नाम तर्हि एकस्मिन् पक्षे धमुञ्, अपरस्मिन् पक्षे च तत्र धा प्रत्ययः भवति। तर्हि द्वैधं धमुञ् इत्यस्य धम् इति अवशिष्यते। ञित् वर्तते इति कृत्वा आदिवृद्धिः भवति। एवं खलु, द्वैधम् इति रूपं तत्र सिद्धं भवति। एवञ्च द्विधा, नाम यस्मिन् पक्षे धमुञ् इति न भवति तस्मिन् पक्षे द्विधा इति रूपं भवति। एवमेव त्रैधम् इत्यपि सिद्ध्यति धमुञ् प्रत्यये सति। एवं खलु, त्रिशब्दात् यदा धमुञ् प्रत्ययः भवति तदा। एवमेव त्रिधा, धा प्रत्ययः सति त्रिधा इति। अत्र सर्वत्रापि सुपः लोपः भवति, परन्तु अव्ययानि इमानि सम्पद्यन्ते इति कृत्वा अव्ययादाप् सुपः इत्यनेन सूत्रेण तस्य सुपः लुक् अपि ज्ञेतव्यः इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् तत्र सूत्रे भवति। अत्र किञ्चन वार्तिकम् अस्ति पठितं, तद्वार्तिकम् अधुना अस्माभिः पश्यामः। अधुना वयं पश्यामः। वार्तिकं वर्तते एवं: धमुयन्तात् स्वार्थे डदर्शनं कथयति वार्तिकमिदं। धमुञ् अन्ते यस्य तद्धमुयन्तं तस्मात् धमुयन्तात् स्वार्थे। स्वार्थे इति सप्तम्यन्तं रूपं भवति। डदर्शनं, डप्रत्ययस्य दर्शनं भवति। डस्य दर्शनं डदर्शनं। समीचीनं। तत्र धमुयन्तात् नाम धमुञ् धास्थाने आदेशः भवति खलु, तस्मात् स्वार्थे डप्रत्ययः अपि दृश्यते इति भावः। व्याख्याता कथयति दृशिग्रहणात् क्वचिदेव अयं, नाम दृशिधातोः ग्रहणं कृतं तर्हि क्वचिदेव दृश्यते, नाम तत्र शिष्टप्रयोगानुसारमेव दृश्यते इति, सर्वत्र न दृश्यते इति। नाम प्रयोगाः तथा दृश्यन्ते, अतः तेषां प्रयोगां साधनाय एव इदम्, अयं न सार्वत्रिकः नियमः इति भावः। कथयति उदाह्रियते पथि द्वैधानि इति मूले उच्यते पथि द्वैधानि, द्वैधानि इति रूपं साधनीयानि। कथयति तृणानि इति शेषः, नाम तृणानि, द्वैधानि कानि, द्वैधानि तृणानि कानिचन वर्तन्ते, तानि इति शेषः इत्युच्यते। अग्रे कथ्यते द्वैधम् इत्यस्मात् डप्रत्यये टिलोपे रूपम् इति। द्वैधम् इति अस्ति खलु धमुयन्तात्, द्विशब्दात् धमुञ् प्रत्ययः क्रियते, तर्हि द्वैधम् इति धमुयन्तः शब्दः सिद्धः भवति, तस्मात् डप्रत्ययः क्रियते। द्वैधं ड, द्वैधम् अ, ततः टेः लोपः भवति टेः इत्यनेन। द्वैधम् इत्यत्र टिभागः कः, अम् इति वर्तते, तस्य लोपः भवति। अतः द्वैध द्वैधः, तदनन्तरं बहुवचने जसि सति जश्चसोः सर्वनामस्थानं नपुंसकस्य झलचः नुमागमादिकं विधाय द्वैधानि इति उपधः दीर्घं च विधाय द्वैधानि इति रूपं तत्र सिद्धं भवति। एवं किल। नाम मार्गे तत्र द्विप्रकारकाणि तृणानि यदि भवन्ति तदा वक्तुं शक्नुमः पथि द्वैधानि तृणानि सन्ति इति भावः। समीचीनम्। अग्रे कथयति तदेव व्याख्यात्रा इदमेव उक्तं द्वैधमित्यस्मात् डप्रत्यये टिलोपे रूपम्। अग्रे कथयन्नस्ति न च तसिलादयः प्राक्पाशपः इति डप्रत्ययान्तस्य अपि अव्ययत्वं शङ्क्यं। नाम
द्वैधानि द्वैधमिति खलु प्रयोक्तव्यं, तर्हि द्वैधानि इति कथं प्रयुज्यते? इदम् अव्ययं भवेत् खलु, यतः अव्ययप्रकरणे तत्र तद्धितश्चासर्वविभक्तिः इत्यत्र तसिलादयः प्राक्पाशवः इत्येवं रीत्या परिगणनं कृतमस्ति खलु, एवं किल? तर्हि इति डप्रत्ययान्तस्यापि अव्ययत्वं शङ्क्यं, तर्हि डप्रत्ययान्तः यः शब्दः सिद्धः भवति द्वैधः, तस्यापि अव्ययत्वं भवतु। कथयति? स्वभावतः सत्त्ववचनत्वेन अव्ययत्वासम्भवात् द्वैधानि इति भाष्यप्रयोगाच्च। नाम प्रकृते द्वैध इति शब्दः यः वर्तते तत्र स्वभावतः एव सत्त्ववचनत्वेन तस्य अव्ययत्वं भवति। नाम अव्ययानां तत्र सम्भवः भवति। नाम मार्गे तृणानां बाहुल्यं भवितुम् अर्हति। बाहुल्यमस्य तर्हि अस्य अव्ययत्वेन स्वीकारे नास्ति प्रयोजनम्, एवं किल? तर्हि इदम् अव्ययं नास्ति। नाम तत्र तज्रादयः प्राक्पाशपः इति परिगणने अस्य अन्तर्भावः न भवति। अपि च कारणं तत्र उच्यते द्वैधानि इति भाष्यप्रयोगाच्च। भाष्ये द्वैधानि इति प्रयुक्तम् अस्ति। यदि अव्ययमेव इदम् अभविष्यत् तर्हि तु द्वैधम् इति एव अथवा द्वैधः इत्येव किमपि कश्चन व्यवहारः भवति स्म, परन्तु भाष्ये द्वैधानि इति उक्तं वर्तते। समीचीनम् इति कश्चन विशेषः भवति। धमूयन्तात् स्वार्थदर्शनम् इति वार्तिकस्थम्। समीचीनम्। अधुना अत्र अस्माभिः अग्रिमं सूत्रम् अस्ति पठनीयम्। एधाच्च इत्यस्ति अग्रिमं सूत्रम्। सूत्रे द्वे पदे स्तः, एधात् इति च इति च। एधात् इति पञ्चम्यन्तं भवति, च इति अव्ययपदं भवति इति वयं जानीमः। प्रकृते द्वित्र्योश्च धमुञ् इत्यस्मात् सूत्रात् द्वित्र्योः इत्यनुवर्तते। एकाद्धो ध्युञ्यन्यतरस्याम् इत्यस्मात् सूत्रात् तत्र धः इति अन्यतरस्याम् इति च अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। ततः तत्र सूत्रार्थः उच्यते व्याख्यात्रः। द्वित्रिभ्यां परस्य धा प्रत्ययस्य एधाच् इत्यादेशः स्यात् इत्यर्थः। विशेषेण विधानं द्वित्रिभ्याम् एधाच् इति भवति। कथयति अग्रे? पञ्चम्यास्तसिल् इत्यारभ्य नैव, अग्रे भिन्नः विषयः अस्ति। अस्तु, रूपं साधयामः। द्वेधा त्रेधा इति रूपद्वयं भवति। द्विशब्दात् एधाच्, एधाच् इति अस्मिन् सूत्रे मया एधात् इति पदम् उक्तं खलु, न, असङ्गतम्। एधाच् इति पदम् अस्ति, न तकारान्तं नास्ति, पञ्चमी विभक्तिः नास्ति, परन्तु प्रथमा विभक्तिः अस्ति। प्रथमाविभक्तेः एकवचनम् अस्ति। प्रमादवशात् तथा मया उक्तम्। अतः एधाच् चित् वर्तते, तस्य एधा इति अवशिष्यते। अतः द्वि एधा भत्वात् द्वि इत्यत्र विद्यमानः इकारः लुप्यते। द्वि एधा द्वेधा एवमेव त्रि एधा यस्य चैतन्येन इकारस्य लोपात् परं तृ एधा त्रेधा इति रूपद्वयं तत्र सिद्धं भवति। समीचीनम्। अग्रे तत्र कथयति पञ्चम्यास्तसिल् इत्यारभ्य। पञ्चम्यास्तसिल् इति सूत्रम् अस्माभिः पठितमेव। एधाच्च इत्यन्तैः
विहितप्रत्ययान्तानाम् अव्ययत्वम्। एवं खलु तद्धितश्चासर्वविभक्ति इत्यत्र परिगण्यते किल। पञ्चम्यास्तसिलिति गतप्रकरणे अस्माभिः सूत्रं पठितं। ततः आरभ्य एतावत् पर्यन्तम् एधाच्च, अतः एते एतेषाम् अव्ययत्वं भवति। तद्धितश्चासर्वविभक्तिः। तसिलः प्राक् पाशपः इति तत्र उच्यते खलु। अतः अव्ययकोटौ एते प्रत्ययाः एतत् प्रत्ययान्ताः शब्दाः अन्तर्भवन्ति। ततः अग्रे तत्र सूत्रमिदानीम् आरभ्यते। सूत्रमस्ति याप्ये पाशपु इति। याप्ये इति सप्तम्यन्तं पदं भवति। पाशप् पाशप् इति प्रथमान्तं पदं भवति। एवं किल। तर्हि तत्र प्रकृते नाम किं किम् अनुवर्तते इत्यपि अस्माभिः द्रष्टव्यम्। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतेषाम् अधिकारः अत्र अस्ति। पक्षे तत्र तद्धितेषु समर्थानां प्रथमाद् वा इत्यस्मात् वा इत्यपि अनुवर्तते। अतः पक्षे अत्र विग्रहोऽपि भवति अथवा विग्रहपरकं वाक्यमपि भवत्येव। व्याख्याता कथयति, सूत्रार्थं कथयति, याप्यः कुत्सितः। याप्येति शब्दस्य कोऽर्थः कुत्सितः। निकृष्टप्रतिकृष्टौ अग्रे तत्र किमस्ति, निकृष्टप्रतिकृष्टार्वरेफ याप्यावधामाः रेफ याप्यावमाधमाः निकृष्टप्रतिकृष्टौ। तदनन्तरं किञ्चित् कथने दोषः जातः वा इति। नाम तत्र रेफः यः उपरि स्थाप्यते खलु, निकृष्टप्रतिकृष्टाः इति वा तद्द्रष्टव्यं कोशः एकवारं। नैव सम्यगेव लिखितं, नाम टङ्कणदोषः नास्ति, तत्र पदच्छेदः इत्थम् अवगन्तव्यः। निकृष्टप्रतिकृष्ट अर्वन् शब्दः तत्र विवक्षितः। निकृष्टप्रतिकृष्टार्वरेफ अनन्तरं रेफ इति शब्दः वर्तते। याप्य तदनन्तरम् अवम तदनन्तरम् अधमः इति एते शब्दाः अत्र परिगणिताः वर्तन्ते। अमरकोशे यदि पश्यामः तत्र एकेन श्लोकेन एते शब्दाः परिगणिताः दृश्यन्ते। नाम कुत्सितार्थे याप्यशब्दः प्रयुज्यते इति भावः। एवं किल। ततः तत्र कथयति अप्रवृत्तिनिमित्तकुत्सायाम् अपि कुत्सितः इति वक्ष्यमाणं भवति इति भाष्ये स्पष्टम् इति। अप्रवृत्तिनिमित्तकुत्सायामपि नाम कुत्सायाः प्रवृत्तिनिमित्तकत्वं यत्र नास्ति तत्रापि कुत्सितः इति वक्ष्यमाणं भवति। नाम कुत्सितः इति प्रयोगः भवति इति भाष्ये उक्तं वर्तते। अस्तु, उदाहरणं किं वर्तते अत्र? कुत्सितो भिषक्पाशः इति। भिषक् नाम वैद्यः, सः कुत्सितः। कोऽर्थः? नाम निन्दितः वैद्यः। एवं खलु। तत्र भाष्यस्य कश्चन विचारः उक्तः, अन्यथा निन्दितः वैद्यः भिषक्पाशः। एवमेव यः कोऽपि कुत्सितः भवति, यदि निन्दितः वैयाकरणः सः
अथवा कुत्सितः वैयाकरणः वैयाकरणपाशः। एवं रीत्या तत्र उदाहरणानि साधयितुं शक्यन्ते। आम्, यत्तु व्याख्यात्रा उक्तम् अप्रवृत्तिनिमित्तकुत्सायामपि कुत्सितः यः भवति तादृश अर्थे अपि तत्र प्रत्ययः भवति, पाशप्रत्ययः भवति। परन्तु वक्ष्यमाणं भवति इति नाम अग्रे वक्ष्यते, तर्हि अस्याः पङ्क्तेः स्वारस्यं कदाचित् अग्रे क्वचित् स्पष्टं भविष्यति। समीचीनं। तत्तत्रैव द्रक्ष्यामः च। सद्यः कुत्सार्थे पाशप इति प्रत्ययः भवति इति बुद्धौ स्थापनीयं। पाशपः पाश इति अवशिष्यते, पकारस्य इति संज्ञा भवति, इति संज्ञत्वाच्च लोपः भवति। समीचीनम्। अग्रे अग्रिमं सूत्रम् अधुना पश्यामः। सूत्रं च वर्तते एवं: पूर्णाद् भागे तीयादन् इत्यस्ति। पूर्णात् इति पञ्चम्यन्तं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। भागे इति सप्तम्यन्तं भवति, भागशब्दस्य। तीयात् इति पञ्चम्यन्तं भवति, तीय इति शब्दस्य अन् इति प्रथमान्तं पदं भवति। समीचीनं। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते अधिकाराः अत्र लभ्यन्ते। सूत्रार्थः द्रष्टव्यः। मूले तावत् साक्षात् उदाहरणमेव दत्तं, व्याख्यात्र सूत्रार्थः उच्यते। किं कथ्यते? पूर्णार्थकतीयप्रत्ययान्तात् भागे विद्यमानात् स्वार्थे अन् स्यादित्यर्थः। नाम स्वार्थे अन् प्रत्ययः भवति इति अर्थः अस्य सूत्रस्य वर्तते। स्वार्थे एव अयं प्रत्ययः भवति। कथयति? तर्हि तत्र आदौ उदाहरणं साधयामः। द्वितीयो भागः, द्वितीयः, तृतीयः, स्वरे विशेषः। तर्हि द्वितीयशब्दः द्वेस्तीयः, द्वि इत्यस्मात् द्वेस्तीयः इत्यनेन तीयप्रत्ययः विधीयते। तत्र त्रिशब्दादपि तीयप्रत्यये सति त्रयसम्प्रसारणञ्च तृतीयः इति शब्दः सिद्धः भवति। स च अस्माभिः पूर्वं साधितः एव वर्तते। द्वितीयः भागः इति अर्थो भवति। पूर्णात् भागे इत्युक्तम्। अतः तत्र अन् प्रत्ययः, तर्हि द्वितीय अन् इत्यवस्थायां द्वितीय इत्यत्र यः यकारोत्तरवर्ती अकारः वर्तते तस्य लोपः भवति। द्वितीय द्वितीया। ततः सुप्रत्ययः सस्य ऋत्वविसर्गः सति द्वितीयः इति रूपं सिद्धं भवति। एवं तृतीय इति तीयप्रत्ययान्तात् नाम यः पूर्णार्थकः प्रत्ययः वर्तते तस्मात् अनि सति अपि तत्र तृतीयः इत्येव प्रयोगः सिद्ध्यति। तर्हि तत्र जिज्ञासा भवति, अनि सति अपि द्वितीयः तृतीयः इत्येव प्रयोगः खलु सिद्धः भवति। भागार्थः स्वीकर्तव्यः, सः तु केवलात् शुद्धात् तीयप्रत्ययान्तादपि भागार्थः लभ्यते एव खलु। अतः अन् प्रत्ययस्य विधानं कुतः? किं प्रयोजनम् अस्य अन् प्रत्ययस्य विधानस्य? तदग्रे कथयति, पश्यन्तु। अन्विधेः प्रयोजनमाह। अन्विधिः अन् प्रत्ययस्य विधानमत्र यदुक्तं वर्तते तस्य प्रयोजनं कथयति। किं? स्वरे विशेष इति। नाम स्वरे विशेषः वर्तते। निति सति नित्यादिर्नित्यम् इत्यनेन नित्स्वरः तत्र प्रवर्तते। अयञ्च स्वरः अथवा एतत् स्वरविधानम् अस्माभिः अग्रिमेषु प्रकरणेषु नाम स्वरप्रकरणे अवलोकयिष्यते। समीचीनं। ततः वार्तिकम् अत्र भवति। वार्तिकम् एवम् अस्ति।
तीयादीकक् स्वार्थे वा वाच्यः इत्यस्ति। तीयात् इति पञ्चम्यन्तं पदं भवति, ईकक् इति प्रथमान्तं पदं भवति, स्वार्थे स्वार्थे इति सप्तम्यन्तं पदं भवति, वा इति अव्ययपदं भवति, वाच्यः वाच्यः इति प्रथमान्तं पदं भवति। वार्तिकस्य अर्थः सरलः एव अस्ति, नाम तीयान्तः यः शब्दः तीयप्रत्ययान्तः यश्च पूर्णार्थे विधीयते द्वि अपि च त्रि इति आभ्यां ताभ्यां स्वार्थे ईकक् प्रत्ययः वक्तव्यः। नाम तीयान्तस्य यः अर्थः स एव अर्थः तस्मिन्नेव अर्थे ईकक् प्रत्ययः विकल्पेन भवति इति। समीचीनं। तत्र द्वैतीयकः, द्वितीयः, तार्तीयकः, तृतीयः इति रूपाणि भवन्ति। द्वितीयशब्दात् ईकक् कृतः कित्वा आदिवृत्तिः भवति, द्वैतीय ईक, यस्य चैतन्येन यकारोत्तरवर्जनः अकारस्य लोपः भवति, द्वैतीय ईक, द्वैतीयिक सुप्रत्ययः सस्य ऋत्वविसर्गे सति द्वैतीयकः इति रूपं सिद्धं भवति। पक्षे द्वितीयः इति रूपं भवति। एवमेव तृतीय इति शब्दादपि तत्र ईकक् प्रत्यये परतः आदिवृद्धौ तार्तीय ईक, तार्तीयीकः इति तार्तीयीकः इति रूपं सिद्धं भवति। यस्मिन् पक्षे ईकक् न भवति तत्र तु तृतीयः इति प्रयोगस्तु भवत्येव। व्याख्याता कथयति, वार्तिकमिदं दृष्टं सामिति सूत्रभाष्ये स्थितं, तत्र इदं वार्तिकम् उक्तं वर्तते। अत्र प्रसङ्गानुरोधेन उक्तम्। अग्रे पुनः एकं वार्तिकं वर्तते, न विद्यायाः इति। विद्यायाः इति पञ्चम्यन्तं न इति अव्ययं भवति। व्याख्याता कथयति, वार्तिकमिदमपि तत्रैव स्थितं, नाम इदं वार्तिकमपि तत्रैव अस्ति, तत्रैव स्थितम् अस्ति, तत्रैव पठितम् अस्ति इति भावः। समीचीनं। कथयति अग्रे, विद्यावृत्तेः तीयप्रत्ययान्तात् ईकक् नेत्यर्थः। एवं खलु। तर्हि किं रूपम् इति चेत् द्वितीया तृतीया विद्या इत्येव। नाम विद्या काचित् तृतीया अपि विवक्षिता यदि तत्र ईकक् तीयान्तात् स्वार्थे न भवति। तत्र तु द्वितीया विद्या अथवा तृतीया विद्या इत्येवमेव रूपम्। द्वैतीयिकी विद्या इति तु न भवति, तार्तीयिकी विद्या इत्यपि न भवति। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे अनयोः वार्तिकयोः च भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे अत्र सूत्रमस्ति, प्रागेकादशभ्योश्छन्दसि इति। सूत्रे तत्र प्राक् इति प्रथमं पदं भवति, अव्ययभूतमिदं पदं भवति। एकादशभ्यः इति द्वितीयं पदं भवति, पञ्चम्यन्तमिदं पदं भवति। अछन्दसि अच्छन्दसि इति तृतीयं पदं भवति। न छन्दः अछन्दः, तस्मिन् अछन्दसि अच्छन्दसि एवं रीत्या नञ् तत्पुरुषसमासः अत्र अवगन्तव्यः। समीचीनं। ततः अत्र किं किम् अनुवर्तते इति द्रष्टव्यं। पूर्णात् भागेति यादन् इत्यस्मात् पूर्णात् भागे अन् एतानि पदानि अनुवर्तन्ते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। तत्र
शेषपूर्णेन सूत्रं व्याचष्टे, नाम यावदपेक्षितं तावदेव पठित्वा सूत्रस्य व्याख्यानम् अर्थकथनं करोति ग्रन्थकारः इति कथयति व्याख्याता। किं कथयति? पूर्णप्रत्ययान्ताद् भागे अन् इति मूले पश्यन्तु। अर्थात् सूत्रं तेन सह योजनीयं, यः अर्थः उक्तः तर्हि समग्रः सूत्रार्थः अस्माकं सविधे लभ्यते। नाम प्राग् एकादशभ्यः, नाम आरम्भात् एकादशी या संख्या वर्तते तस्याः पूर्वं पूर्णप्रत्ययान्तात् भागे अन् प्रत्ययः भवति। अछन्दसः विषये, नाम लौकिके विषये गम्यमाने इति सूत्रस्य अर्थः। एवं खलु? तदेव व्याख्याता कथयन्नस्ति। द्वितीयतृतीयशब्दाभ्यां पूर्वसूत्रेण सिद्धत्वात् सिद्धान्तं कञ्चन कथयन्नस्ति। द्वितीयतृतीयशब्दाभ्यां पूर्वसूत्रेण सिद्धत्वात् चतुर्थादिदशमशब्दपर्यन्तविषयकम् इदम् इति अभिप्रेत्य उदाहरति। एवं किल? द्वितीय अपि च तृतीय इति आभ्यां शब्दाभ्यां तु अनः उदाहरणं पूर्वं सम्पन्नं। तर्हि इदानीं चतुर्थ इति शब्दादारभ्य दशमपर्यन्तम् एकादशी संख्या नान्तर्भवति, अतः ततः प्राग् इत्युक्तम्। एवं खलु? अतः दशमशब्दपर्यन्तविषयकमिदं, नाम चतुर्थ इत्यतः आरभ्य दशम एतावत्पर्यन्ताः ये शब्दाः वर्तन्ते, चतुर्थ पञ्चम षष्ठ सप्तम अष्टम नवम दशम, एतेभ्यः एव अत्र अन् वक्तव्यः भवति। अतः तत्र तत्र द्वितीयसङ्ख्यातः वा तृतीयसङ्ख्यातः वा प्रत्ययस्य उदाहरणं न क्रियते, चतुर्थ इति सङ्ख्यातः एव प्रत्ययः तत्र उदाह्रियते। चतुर्थ इति समीचीनं। तर्हि तत्र कथयति अग्रे, न च अनेन एव सिद्धत्वात् पूर्वसूत्रं किमर्थमिति शङ्क्यं। तर्हि अनेनैव सूत्रेण अन् इत्युच्यताम्। तर्हि प्राक्तनं सूत्रं किमर्थम् उक्तं? पूर्णाद्भागेति यादन् इति न शङ्क्यं, नाम एतादृशी शङ्का न कर्तव्या। कुतः? तस्य छन्दस्यपि प्रवृत्त्यर्थत्वात्, नाम तत्र तेन छन्दसि अपि अन् विधीयते। लोके तु अस्त्येव, छन्दसि वेदे अपि अस्त्येव इति। अत्र तु इतः तु नाम चतुर्थ इत्यतः दशमे इति एतावत्पर्यन्तं तु अयम् अन् केवले अछन्दस्येव, नाम छन्दसः विषयेन लौकिके विषये गम्यमाने एव इति भावः। समीचीनं। तर्हि कथं विग्रहः क्रियते? तदेव तत्र चतुर्थो भागः, चतुर्थशब्दात् अन् प्रत्ययः, अन्या प्रक्रिया अस्माभिः ज्ञायते एव। यस्य चैतन्येन चतुर्थ इत्यत्र अकारस्य लोपः भवति। चतुर्थ सुप्रत्ययः सस्य ऋत्वविसर्गे सति चतुर्थः इति प्रयोगः तत्र सिद्धः भवति। एवमेव पञ्चमो भागः पञ्चमः, अत्रापि अन् प्रत्ययः भवति, अनि सति पञ्चमः इति रूपं सिद्धं भवति। उभयत्रापि अत्र तदेव, नाम स्वरः कारणं भवति, नाम नित्स्वरः कारणं भवति, अतः अन् प्रत्ययस्य विधानम्। अत्रापि चतुर्थपि पञ्चम इति, चतुर्थ किञ्च पञ्चम इति एतदुदाहरणद्वयमेव कुतः दत्तं? यतः इतः अग्रे षष्ठ अपि च अष्टम इत्यत्र उभयत्रापि प्रत्ययान्तरमपि अपेक्षितम्, अतः तस्य परिगणनम् अग्रे क्रियते। सप्तमशब्दस्य उदाहरणं तु अत्र भवितुम् अर्हति, परन्तु षष्ठ अपि च अष्टम आभ्यां कश्चन भिन्नः प्रत्ययः अपि वक्ष्यते, अतः उदाहरणद्वयमेव अत्र चतुर्थः पञ्चमः इति प्रदत्तम्। अग्रिमं सूत्रं पठामः। सूत्रं वर्तते षष्ठाष्टमाभ्यां ञच इत्यस्ति। षष्ठाष्टमाभ्याम् इति पञ्चम्यन्तं भवति, पञ्चमीविभक्तेः द्विवचनान्तं भवति। ञः ञ इति प्रथमान्तं भवति, लुप्तप्रथमाकम् इदं पदं भवति, नाम प्रथमायाः अत्र आर्षः लुक् जातः अस्ति।
च च इति अव्ययपदं भवति। समीचीनं। षष्ठश्च अष्टमश्च षष्ठाष्टमौ इति इतरेतरयोगद्वन्द्वः तत्र भवति। प्रकृते प्रागेकादशभ्योश्छन्दसि इत्यस्मात् सूत्रात् प्रागेकादशभ्योच्छन्दसि इति अस्मात् सूत्रात् अच्छन्दसि इत्यनुवर्तते। पूर्णाद्भागे तीयादन् इत्यस्मात् सूत्रात् पूर्णाद्भागे अन् इति इमानि पदानि अनुवर्तन्ते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। समर्थानां प्रथमाद् वा इत्यस्मात् वा इत्यपि। तत्र मूले साक्षात् उदाहरणानि एव दत्तानि। एकं वाक्यम् उक्तं चादन् इति। तत्र व्याख्याता कथयति पूर्वसूत्रविषये इति शेषः, नाम षष्ठ अपि च अष्टम आभ्यां ञप्रत्ययः अपि भवति। पूर्वसूत्रविषयः नाम तदेव पूर्णाद् भागे अन्। ञ इति लुप्तप्रथमाकं तदुक्तमेव। ञे आदिवृद्धिः नाम ञप्रत्ययः परतः भवति तदा आदिवृद्धिः भवति। अतः षष्ठो भागः षाष्ठः इति उदाहरणं भवति। व्याख्याता कथयति चादन्, मूले उक्तं खलु चकारात् अन् अपि भवति इति, नाम पक्षे अन् प्रत्ययपक्षे षष्ठः इत्यपि प्रयोगः भवति। अतः षष्ठो भागः षाष्ठः षष्ठः इति प्रयोगद्वयं भवति। एवमेव अष्टमो भागः आष्टमः अष्टमः इति प्रयोगद्वयं तत्रापि भवत्येव। समीचीनं। कथयति व्याख्याता इह न यथासङ्ख्यं व्याख्यानात्, नाम षष्ठ इत्यस्मात् ज्ञ एव भवतु, अष्टम इत्यस्मात् अन् एव भवतु इति न भवति। कुतः? व्याख्यानात्। व्याख्यानं च लक्ष्यं दृष्ट्वैव भवति, नाम लक्ष्यं दृष्ट्वा एव निर्णयः क्रियते। यद् अत्र यथासङ्ख्यनियमस्य प्रवृत्तिः न भवति इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना द्रष्टव्यं। सूत्रं वर्तते एवं मानपश्वङ्गयोः कन्लुकौ च। तत्र मानपश्वङ्गयोः इति एकं पदं भवति। सप्तमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। कन्लुकौ इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। प्रकृतसूत्रं प्रति षष्ठाष्टमाभ्याम् इति यद् गतसूत्रं पठितं, षष्ठाष्टमाभ्यां ञ च इत्यस्मात् सूत्रात् षष्ठाष्टमाभ्याम् इति अनुवर्तते। पूर्णाद् भागे तीयादन् इत्यस्मात् सूत्रात् पूर्णाद् भागे इति पदद्वयम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। ततः तत्र सूत्रार्थः कर्तव्यः। व्याख्याता कथयति ज्ञस्य अनोवेति। मूले किमुक्तं द्रष्टव्यं। षष्ठाष्टमशब्दाभ्यां क्रमेण कल्लुकौ स्तः माने पश्वङ्गे च वाच्ये, नाम यथासङ्ख्यमनुदेशसमानाम् इति नियमः अत्र प्रवर्तते। षष्ठ अपि च अष्टम आभ्यां शब्दाभ्यां क्रमेण कन् प्रत्ययोऽपि भवति, लुक् इत्यपि भवति। एवं खलु? माने पश्वङ्गे च वाच्ये, नाम मानार्थे, क्रमशः मानार्थे पश्वङ्गे च वाच्ये। उदाहरणेषु इतोपि स्पष्टीभविष्यति विषयः। समीचीनम् इति अयं सूत्रार्थः वर्तते। व्याख्याता कथयति चादन् इति, नाम मूले उक्तं खलु न चकारात् अन् प्रत्ययोऽपि भवति इति भावः। नैव तत्तु अग्रे, तत्तु मया प्राक्तनं पठितं।
अष्टमशब्दात् पूर्वसूत्रविहितस्य यप्रत्ययस्य अनप्रत्ययस्य च अनेन लुगित्यर्थः इति। अस्तु, अष्टमशब्दात् इत्यतः अग्रिमपाठे द्रक्ष्यामः। सूत्रार्थे इतोपि यत्र चिन्तनं कर्तव्यमस्ति तद् अग्रिमपाठे करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागिवीयप्रकरणस्यास्य अस्माकं क्रमे तत्र तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।